गोपिका जीवनस्मरणं गोविंदा गो श्री लीला सुखदेव महाराज की श्री कृष्ण कर्णामृतं प्रथमाश्वासः चिंतामणिः जयति सोमगिरिर्गुरुर्मे शिक्षा गुरुश्च भगवान् शिखिपिञ्च मौलिः यत्पादकल्पतरुपल्लवशेखरेषु लीला स्वयंवररसं लभते जयश्रीः अस्ति स्वस्तरुणीकराग्रविगलत्कल्पप्रसूनाप्लुतं वस्तुप्रस्तुतवेणुनादलहरी निर्वाणनिर्व्याकुलं स्रस्तस्रस्तनिरुद्धरी विलसद्गोपी सहस्रावृतं हस्तन्यस्तनतापवर्गम् अखिलोदारं किशोराकृति चातुर्यैकनिधानसीमचपलापाङ्गश्चटामन्दरं लावण्यामृतवेजिराजदृशं लक्ष्मीकटाक्षादृतं कालिन्दी पुलिनाङ्गणप्रणयिनं कामावतारङ्कुरं बालं नीलममीवयं मधुरिमस्वाराज्यमाराध्नुमः वर्गोत्तंसविलासि कुन्तलभरं माधुर्यमग्नाननं प्रोन्मीलन्नवयौवनं प्रविलसद्वेणुप्रणादामृतम् आपेन स्तनकुड्मलाभिरभितो गोपीभिराराधितं ज्योतिः चेतसि नश्चकास्ति जगताम् एकाभिरामाद्भुतं मधुरतरस्मितमृतविमुग्धमुखं बुरुहं मदशिखिपिञ्छलाञ्छितमनोज्ञकचप्रचयं विषयविषामिषग्रसनगृध्रुषि चेतसि मे विपुलविलोचनं किमपि धाम चकस्ति चिरं मुकुलायमाननयनं भुजं विभोः मुरलीनिनादमकरन्दनिर्भरं मुकुरायमाण मृदुगण्डमण्डलं मुखपङ्कजं मनसि मे विजृम्भतां कमनीयकिशोरमुग्धमूर्तेः कलवेणुक्वणितादृताननेन्दोः मम वाचि विजृम्भतां मुरारे मधुरिं न कणिकापि कापि कापि मदशिखण्डि शिखण्डविभूषणं मदामन्थरमुग्धमुखम्बुजं व्रजवधूनयनाञ्चलवञ्चितं विजयतां मम वाङ्मयजीवितं पल्लवारुणपाणिपङ्कजसङ्गिवेणुरवाकुलं फुल्लपाटलपाटलीपरिवादिपादसरोरुहम् उल्लसन्मधुराधरद्युतिमञ्जरी सरसानम् वल्लवी कुचकुम्भकुङ्कुमपङ्किलं प्रभुनाश्रये अपङ्गरेखाभिरभङ्गुराभिः अनङ्गलीलारसरञ्जिताभिः अनुक्षणं वल्लवसुन्दरीभिः अभ्यर्च्यमानं विभुमाश्रयामहे हृदये मम हृद्यविभ्रमाणां हृदयं हर्षविशाललोलनेत्रं तरुणं व्रजबालसुन्दरीणां तरलं किञ्चन धाम सन्निधत्तं निखिलभुवनलक्ष्मी नित्यलीलास्पदाभ्यां कमलविपिनवेथे गर्वसर्वङ्कषाभ्यां प्रणवदभयदानप्रौढिगाढोद्धताभ्यां किमपि वहतु चेतः कृष्णपादाम्बुजाभ्यां प्रणयपरिणताभ्यां प्राभवालम्बनाभ्यां प्रतिपदललिताभ्यां प्रत्यहं नूतनाभ्यां प्रतिमुहुरधिकाभ्यां प्रस्तुवल्लोचनाभ्यां प्रभवतु हृदये नगा प्राणनाथकिशोरः माधुर्यवारिधि मदान्धतरङ्गभङ्गी शृङ्गारसङ्कलितसीतकिशोरवेषम् आमन्दकासललितानलचन्द्रबिम्बम् आनन्दसंप्लवमनुप्लवतां मनो मे
अव्याजमञ्जुलमुखम्बुजमुग्धभावैः आस्वाद्यमान निजवेणुविनोदनादम् आक्रीडताम् अरुणपादसरोरुहाभ्याम् आर्द्रे मदीयहृदये भुवनार्द्रमोजः मणिनूपुरवाचालम् वन्दे तच्चरणं विभोः ललितानि यदीयानि लक्ष्माणि व्रजवीथिषु मम चेतसि स्फुरतु वल्लवी विभो मणिनूपुरप्रणये मञ्जुसिञ्चितं कमलावनेचरकलिन्दकन्यका कलहंसकण्ठकलकोजितादृतम् करुणारुणकरुणामय विपुलायतनयनं कमलाकुचकलशीभरपुलकीकृतहृदयं मुरलीरवतरलीकृतमुनिमानसनलिनं मम खेलति मदचेतसि मधुराधरममृतम् आमुग्धमर्दनयनं भुजचुम्ब्यमान हर्षाकुलव्रजवधू मधुराननेन्दोः आरब्धवेणुरवम् आदिकिशोरमूर्तेः आविर्भवन्ति मम चेतसि केऽपि भावाः कलक्वणितकङ्कणं करनिरुद्धपीताम्बरं क्रमप्रसृतकुन्तलं गलितबर्हभूषं विभोः पुनः प्रसृतिचापलं प्रणयिनी भुजायन्त्रितं मम स्फुरतु मानसे मदनकेलिसंयोत्थितम् स्तोकस्तोकनिरुध्यमानमृदुलप्रस्यन्ति मन्दस्मितं प्रेमोद्भेदनिरर्गल प्रसृमरप्रव्यक्तरोमोद्गमं श्रोतृश्रोत्रमनोहर व्रजवधूलीलामिथुजल्पितं मिथ्यास्वापमुपास्महे भगवता क्रीडानिमीलदृशक विचित्रपत्राङ्कुरशालिबाला स्तनान्तरं मौनिमनोन्तरं वा अपास्य वृन्दावनपादपास्यम् उपास्यमन्यन्न विलोकयामः सार्धं समृद्धैः अमृतायमानैः आध्मायमानैः मुरलीनिनादैः मूर्धाभिषिक्तं मधुराकृतीनां बालं कदा नामविलोकयिष्ये शिशिरीकुरुते कदा नुनः शिखिपिञ्चाभरणशिशुः दृशोः युगलं विगलं मधुद्रवस्मितमुद्रा मृदुना मुखेन्दुना कारुण्यकर्पूरकटाक्षनिरीक्षणेन तारुण्यसंवलितशैशववैभवेन आपुष्णता भुवनमद्भुतविभ्रमेण श्रीकृष्णचन्द्रशिशिरीकुरुलोचनं मे कदा वा कालिन्दी कुवलयदलश्यामलतराः कटाक्षालक्ष्यन्ते किमपि करुणावीचिनिचितः कदा वा कन्दर्पप्रतिभटजटाचन्द्रशिशिराः किमप्यन्तस्तोषं ददति मुरलीकेलिनिनदाः अधीरमालोकितमार्द्रजल्पितं गतं च गम्भीरविलासमन्थरम् अमन्दमालिङ्गितमाकुलोन्मदस्मितं च तेनाथ वदन्ति गोपिकाः अस्तोकस्मितभरमायतायताक्षं निःशेषस्तरमृदितं व्रजङ्गनाभिः निःसीमस्तबकितनीलकान्तिधारं दृश्यासं त्रिभुवनसुन्दरं मखस्ते मयि प्रसादं मधुरैः कटाक्षैः वंशीनिनादानुचरैः विधेहि त्वयि प्रसन्ने किमिहापरैः नः त्वय्यप्रसन्ने किमिहापरैः नः निबद्धमुग्धञ्जलिरेषयाचे नीरन्ध्रदैत्योन्नतमुक्तकण्ठं दयाम्बुधे देव भवत्कटाक्षदाक्षिण्यलेशेन सकृन्निषिञ्चे पिञ्चावतं सरचनोचितकेशपाशे पीनस्तनी नयनपङ्कजपूजनीये चन्द्रारविन्द विजयोद्यतवक्त्रबिम्बे चापल्यमेति नयनं तव शैशवेनः
त्वच्चैशवं त्रिभुवनाद्भुतमित्यवैमि यच्चापलं च ममावाग् अविवादगम्यं तत्किं करोमि विरणन् मुरळीविलासमुग्धं मुखाम्बुजम् उदीक्षितुमीक्षणाभ्याम् पर्याचितामृतरसानि पदार्थभङ्गी फल्गूनि वल्गितविशालविलोचनानि बाल्याधिकानि मदवल्लभभावितानि भावे लुठन्ति सुदृशां तव जल्पितानि पुनः प्रसन्नेन मुखेन्दुतेजसा पुरोवतीर्णस्य कृपामहम्बुधेः तदेव लीला मुरळीरवामृतम् समाधिविघ्नाय कदा मे भवेत् भावेन मुग्धचपलेन विलोकनेन मन्मानसे किमपि चापलमुद्वहन्तं लोलेन लोचनरसायनमीक्षणेन लीलाकिशोरमुपगोहितुमुत्सुकोऽस्मि अधीरबिम्बादविभ्रमेण हर्षार्द्रवेणुस्वरसम्पदा च अनेन केनापि मनोहरेण हाहन्त मनोधुनोति यावन्न मे निखिलमर्मदृढा विघात निस्सन्धिबन्धनमुदेत्यसवोपतापः तावद्विभो भवतु तावकवक्त्रचन्द्रचन्द्रादपद्विगुणिता मम चित्तधारा यावन्न मे नरदशादशमीदृशोऽपि रन्ध्रादुदेति चिवीकृतसर्वभव लावण्यकीभवनं तव तावदेतु लक्ष्म्याकाशमुत्क्वणित वेणुमुखेन्दुबिम्बम् आलोललोचनविलोकितकेलिधारा नीराजितग्रशरणेः करुणाम्बुराशेः आर्द्राणि वेणुनिनदैः प्रतिनादपूरैः आकर्णयामि मणिनूपुरसज्जितानि हे देव हे दैत्य हे जगदेकबन्धो हे कृष्ण हे चपल हे करुणैकसिन्धो हे नाथ हे रमण हे नयनाभिराम हा हा कदानुभवितासि पदं दृशोर्मे अमून्यधन्यानि दिनान्तराणि हरे त्वदालोकनमन्तरेण अनाथबन्धो करुणैकसिन्धो हाहन्त कथं नयामि किमिव शृणुमः कस्य ब्रूमः कथं कृतमाशया कथयत कथां धन्यामन्यामहो हृदयेशयः मधुरमधुरस्मेराकारे मनोनयनोत्सवे कृपणा कृष्णे तृष्णाचिरं बत लम्बते आभ्यां विलोचनाभ्याम् अम्बुजदललितलोचनं बालं त्वाभ्यामपि परिरब्धुं दूरे मम हन्तदैवसामग्री अश्रान्तस्मितमरुणारुणाधरोष्टं हर्षार्द्रद्विगुणमनोज्ञवेणुगीतं विभ्राम्यति विपुलविलोचनार्धमुग्धं वीक्षिष्ये तव वदनाम्बुजं कदा नु लीलायताभ्यां रसशीतलाभ्यां नीलारुणाभ्यां नयनाम्बुजाभ्याम् आलोकयेति अद्भुतविभ्रमाभ्यां बालः कदा कारुणिककिशोरः बहुलचिकुरभारं बद्धपिञ्चावतंसं चपलचपलनेत्रं चार्बिम्बाधरोष्टं मधुरमृदुलहासं
मन्थरोदरलीलं मृगयति नयनं मे मुग्धवेषं मुरारेः बहुलजलदच्छायाचोरं विलासभरालसं मदशिखिशिखालीलोत्तंसं मनोज्ञमुखाम्बुजं कमपि कमलापाङ्गोदग्रप्रपन्नजगज्जितं मधुरिमपरिपागोद्रेकं वयं मृगयामहे परामृश्यं दूरे परिषदि मुनीनां व्रजवधूदृशां दृश्यं शश्वति त्रिभुवनमनोहारिवपुषम् अनामृश्यं वाचाम् अनिदमुदयानामपि कदादरीदृश्ये देवं दरदलितनीलोत्पलनिभम् लीलाननाम्बुजमधीरमुदीक्षमाणं नर्माणि वेणुविवरेषु निवेशयन्तं दोलायमाननयनं नयनाभिरामं देवं कदानुदयितं व्यतिलोकयिष्ये लग्नं मुहुः मनसि लम्पटसम्प्रदायी लेखाविलेखनरसज्ञमनोज्ञवेषं लज्जन्मृदुस्मितमधुस्नपिताधरां सुराकेन्दुलालितमुखेन्दुमुकुन्दमाल्यम् अहिमकरकरनिकर मृदुमृदितलक्ष्मी सरसतरसरसुरुह सदृशदृशि देवे व्रजयुवति रतिकलहविजयिनि जलीला मदमुदितवदन शशि मधुरिमणिलीये करकमलदलदलित ललिततरवंशे कलनिनदगलदमृतसर्घनसरसि देवे सगजरसभरभरित दरहसितवीथी सततवहदधरमणि मधुरिमणिलीये कुसुमशरसरसमर कुपितमदगोपी कुचकलसघुसृणरसलसदुरसि देवे मदलुलित मृदुखसितमुषिससतिलोभा मुहुरधिकमुखकमल मधुरिमणिलीये आनम्राम् अचितभ्रुवोरुपचिताम् अक्षीणपद्माङ्कुरेषु आलोलाम् अनुरागिणो नयनगो आर्द्रां मृदु जल्पिते आताम्राम् अधरामृते मदकलाम् अम्लानवंशीरवेषु आशास्ते मम लोचनं व्रजशिशोः मूर्तिं जगन्मोहिनीं तत्कैशोरं तच्च वक्त्रारविन्दं तत्कारुण्यं ते च लीलाकटाक्षाः तत्सौन्दर्यं सा च मन्दस्मितश्रीः सत्यं सत्यं दुर्लभं दैवतेषु विश्वोपप्लवसमनैकबद्धदीक्षं विश्वासस्तवकितचेतसां जनानां पश्यामः प्रतिनवकान्तिकन्दलार्द्रं पश्यामः पतिपतिशैशवं मुरारेः मौलिश्चन्द्रकभूषणा मरकतस्तम्भाभिरामं वपुः वक्त्रं चित्रविमुग्धहासमधुरं बाले विलोले दृशौ वाचशैशवशीतल मदगजश्लाघ्यविलासस्थितिः मन्दं मन्दमये कयेशमथुरावीथीम् इतो गाहते पादौ पादविनिर्जिताम्बुजवनौ पद्मालयालङ्कृतौ पाणिवेणुविनोदनप्रणयिनौ पर्याप्तशिल्पश्रियौ बाहू दोहदभजनं मृगदृशां माधुर्यधरागिरो वक्त्रं वाग्विभवाति लङ्घितमहो बालं किमे तन्मगः वर्गं नाम विभूषणं बहुमतं वेषाय शेषैरलं वक्त्रं द्वित्रिविशेषकान्तिलहरीविन्यासधन्याधरं शीलैः अल्पधियाम् अगम्यविभवैः शृङ्गारभङ्गिमयं चित्रं चित्रमहो विचित्रितमहो चित्रं विचित्रं महः अग्रे समग्रयति कामपि केलिलक्ष्मीम् अन्यासु दिक्ष्वपि विलोचनमेव साक्षी हाहन्त हस्तपथदूरमहो किमेतति आसीत् किशोरमयं जगत्त्रयं मे
चिकुरं बहुलं विरलं भ्रमरं मृदुलं वचनं विपुलं नयनम् अधरं मधुरं वदनं ललितं चपलं चरितं नु कदानुभवे परिपालयनः कृपालय इति असकृज्जल्पितमात्मबान्धवः मुरळी मृदुलस्वनान्तरे विभुः आकर्णयिता कदानु नः कदानु कस्यां विपद्दशायां कैशोरगिन्दिः करुणाम्बुधिः विलोचनाभ्यां विपुलायताभ्यां व्यालोकयिष्यन्ने विषयीकरोति मधुरमधरबिम्बे मञ्जुलं मन्दगासे शिशिरममृतवाक्ये शीतलं दृष्टिपाते विपुलमरुणनेत्रे विश्रुतं वेणुनादे मरकतमणिनीलं बालम् आलोकयेनु माधुर्यादपि मधुरं मन्मथता तस्य किमपि कैशोरं चापल्यादपि चपलं चेतो ममहरति हन्त किं कुर्मः वक्षस्थले च विपुलं नयनोत्पले च मन्दस्मिते च मृदुलं मदजल्पिते च बिम्बाधरे च मधुरं मुरलीरवे च बालं विलासनिधिमाकलये कदानु आर्द्रावलोकितदया परिणद्धनेत्रम् आविष्कृतस्मितसुधा मधुरादरोष्टम् आद्यं पुमांसम् अवतंसितबर्हिबर्हम् आलोकयन्ति कृतिनः कृतपुण्यपुञ्जाः मारस्वयं नु मधुरद्युतिमण्डलं नु माधुर्यमेव नु मनोनयनामृतं नु वाणीब्रिजानु मम जीवितवल्लभो नु बालोऽयमभ्युदयते मम लोचनाय बालोऽयमालोलविलोचनेन वक्त्रेण चित्रीकृतदिङ्मुखेन वेषेण घोषोचितभूषणेन मुग्धेन दुग्धे नयनोत्सुकं नगे आन्दोलिताग्रभुजमाकुलनेत्रलीलम् आर्द्रस्मितार्द्र वदनाम्बुजचन्द्रबिम्बं सिञ्चनभूषणसतं सिकिपिञ्चमौलिं शीतं विलोचनरसायनम् अभ्युपैति पशुपालबालपरिषद्विभूषणं शिशुरेश शीतलविलोललोचनः मृदुलस्मितार्द्रवदनेन्दुसम्पदा मदयन्मदीयहृदयं विगाहते तदिदमुपनतं तमालनीलं तरलविलोचनतारकाभिरामं मुदितमुदितवक्त्रचन्द्रबिम्बं मुखरितवेणुविलासजीवितं मे चापल्यसीम चपलानुभवैकसीम चातुर्यसीम चतुरानशिल्पसीम सौरभ्यसीम सकलाद्भुतकेलिसीम सौभाग्यसीम तदिदं व्रजभाग्यसीमे माधुर्येण द्विगुणशिशिरं वक्त्रचन्द्रं वहन्ती वंशीमीति विगलदमृतस्रोतसा छेचयन्ती मद्वाणीनां विकरणपदं
मत्तसौभाग्यभाजां मत्पुण्यानां परिणतिरहो नेत्रयोः सन्निधत्ते तेजसेस्तु नमो धेनुपालिने लोकपालिने राधापयोदरोत्सर्गसायिने शेषसायिने धेनुपालदयितास्तनस्थली धन्यकुङ्कुमसनाथकान्तये वेणुगीतगतिमूलवेधसे तेजसे तदिदमो नमो नमः मुद्रुक्वणन्नूपुरमन्थरेण बालेन पादाम्बुजपल्लवेन अनुक्वणन् मञ्जुळवेणुगीतम् आयाति मे जीवितमात्तकेळि सोऽयं विलासमुरळीनिनदामृतेन सिञ्जन्नुदञ्चितमिदं मम कर्णयुग्मम् आयाति मे नयनबन्धुरनन्यबन्धुः आनन्दकन्दलित केलिकटाक्षलक्ष्यः दूराद्विलोकयति वारणखेलगामी धाराकटाक्षभरितेन विलोचनेन आराधुपैति हृदयङ्गमवेणुनाद वेणीरुघेन दशनावरणेन देवके त्रिभुवनसरसाभ्यां दीप्तभूषापदाभ्यां दृशि दृशि शिशिराभ्यां दिव्यलीलाकुलाभ्याम् अशरणशरणाभ्याम् अद्भुताभ्यां पदाभ्याम् अयमयमनुकूजति वेणुः आयाति देवगे सोऽयं मुनीन्द्रजनमानसतापहारी सोऽयं मदव्रजवधूवसनापहारी सोऽयं तृतीयभुवनेश्वरदर्पहारी सोऽयं मदीयहृदयाम्बुरुहापहारी सर्वज्ञत्वे च मौध्ये च सार्वभौममिदं मम निर्विशन्नयनं तेजो निर्वाणपदमस्तु ते कृष्णानमेतत्पुनरुक्तशोभम् उष्णेतरां शोभोदयं मुखेन्दुः तृष्णाम्बुराशिं द्विगुणीकरोति कृष्णाह्वयं किञ्चन जीवितं मे तदेतताताम्रविलोचनश्रीसम्भाविताशेषविनम्रवर्गम् मुहुमुरारेः मधुराधरोष्ठं मुखाम्बुजं चुम्बति मानसं मे करौ सरदुदञ्चिताम्बुजविलासशिक्षागुरु पदौ विबुधपादपप्रथमपल्लवोल्लङ्घिनौ दृशौ दलितदुर्मदत्रिभुवनोपमानश्रियौ विलोकय विलोचनामृतम् अहो महच्छैशवम् आचिन्वानमघन्यघन्यघनिसाकारान् विकारक्रमान् आरुन्धानम् अरुन्धती हृदयमप्यार्द्रस्मितास्य श्रिया आतन्वानम् अनन्यजन्मनयनश्लाघ्यम् अनर्घ्यां दशाम् आमन्दं व्रजसुन्दरीस्तनतटी साम्राज्यम् उजृम्भते समुच्छ्वसितयौवनं तरलशैशवालङ्कृतं मदच्छुरितलोचनं मदनमुग्धहासामृतं प्रतिक्षणविलोकनं प्रणयपीतवंशीमुखं जगत्त्रयविमोहनं जयति मामकं जीवितम् चित्रं तदेतच्चरणारविन्दं चित्रं तदेतन्नयनारविन्दं चित्रं तदेतद्वदनारविन्दं चित्रं तदेतत्पुनरम्बचित्रम् अखिलभुवनैकभूषमधिभूषित जलधिदुहितृकुचकुम्भं व्रजयुवती हारावलिमरकतनायक महामणिं वन्दे कान्ताकचग्रहणविग्रहबद्धलक्ष्मी खण्डाङ्गरागरसरञ्जितमञ्जुलश्रीः गण्डस्थले मुकुरमण्डलखेलमानघर्माङ्कुरं किमपि खेलति कृष्णतेजगा मधुरं मधुरं वपुरस्य विभोः मधुरं मधुरं वदनं मधुरं मधुगन्धिमृदुस्मितमेतदहो मधुरं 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 मधुरम्
శృంగారరససర్వస్వం సికిపించవిభూషణం అంగీకృతనరాకారం ఆశ్రయే భువనాశ్రయం. నాద్యాపి పశ్యతి కదాచన దర్శనేన చిత్తేన చోపనిషదా సుదృశాం సహస్రం సత్వం చిరం నయనయో నయోపదవ్యం. స్వామిన్ కయాను కృపయా మమ సన్నిధత్సే కేయం కాంతి కేశవత్వన్ముఖేందోః కోయం వేషః కోపి వాచాం భూమి సేయం సోయం స్వాదునా మంజులశ్రీః భూయో భూయో భూయశః తాన్నమామి. వదనేంద్రినిర్జితశశీ దశదా దేవ పదం ప్రపద్యతే అధికాం శ్రియం అశ్నుతేతరాం తవ కారుణ్య విజృంభితం కియతి. తత్వన్ముఖం కథమివాబ్జ సమానకక్ష్యం వాంగ్మాధురీ బహుళపర్వకలా సమృద్ధం. తత్కిం బ్రువే కిమపరం భువనైకకాంతం యస్య త్వదానన సమా సుషమా సదా స్యాతి. శుశ్రూషసే యది వచః శృణు మామకీనం పూర్వైరపూర్వకవిభిః కటాక్షితం యతి నీరాజనక్రమధురం భవదాననేందోః నిర్వ్యాజమర్హతి చిరాయ శశిప్రదీపః. అఖండనిర్వాణరసప్రవాహైః విఖండితాశీషరసాంతరాణి అయంతి తుద్వంత సుధర్ణవాని జయంతి శీతాని తవ స్మితాని. కామం సంతు సహస్రసగా కతిపయే స్వారస్య ధౌరేయకాః కామం వా కమనీయత పరిణతి స్వరాజ్యబద్ధవ్రతః. తైర్నైవం విపదామహే న చ వయం దేవప్రియం బ్రూమహే యత్సత్యం రమణీయత పరిణతిః త్వయ్యేవ పారం గతా. మందారమూలే వదనాభిరామం బింబాధరాపూరితవేణునాదం గోపగోపీజనమధ్య సంస్థం గోపం భజే గోకులపూర్ణచంద్రం. గలద్వ్రీడాలోల మదనవనిత గోపవనిత మధుస్ఫీతం గీతం కిమపి మధురాగా చాపలదురాగా సముజృంభ గుంభ మధుయిమగిరాం మాదృశగిరాం త్వయి స్థానే జాతే దదతి చపలం జన్మ చ ఫలం. భువనం భవనం విలాసిని శ్రీః తనయః తామరశాసనస్పరశ్చ పరిచార పరంపరః సురేంద్రాః తదపి త్వచ్చరితం విభో విచిత్రం. దేవస్త్రిలోకసౌభాగ్యకస్తూరీతిలకాంకురः జియాతి మృదంగనానంగకేళీ లలిత విభ్రమః. ప్రేమదం చ మే కామదం చ మే వేదనం చ మే వైభవం చ మే జీవనం చ మే జీవితం చ మే దైవతం చ మే దేవతాపరం. మాధుర్యేణ విజృంభతాం వాచో నస్తవ వైభవే చాపల్యేన వివర్ధంతాం చింతానస్తవ శైశవే. యాని త్వచ్చరితామృతాని రసనాలేహ్యాని ధన్యాత్మనాం ఏ వాచాపల శైశవ వ్యతికర
राधा पराधोन्मुखा सा या वा भावितवेणुगीतगतयो लीलामुखम्बूरिगे धारावाहिकया वहन्तु हृदये तान्येव मे भक्तिस्त्वयि स्थिरतरा भगवन् यदि स्यात् दैवेन नः फलितदिव्यकिशोरवेशे मुक्तिस्वयं मुकुलिताञ्जलिसेवतेऽस्मान् धर्मार्थकामगतयः समयप्रतीक्षाः जय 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 देव देवदेव त्रिभुवनमङ्गलदिव्यनामधेय जय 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 बालकृष्णदेव श्रवणमनोनयनामृतावतारे तुभ्यं निर्भरहर्षवर्ष विवसावेशस्फुटाविर्भवति भूयश्च फलभूषितेषु सुकृतां भावेषु निर्भासते श्रीमद्गोकुलमण्डनाय मह्युते वाचां विदूरस्फुटते माधुर्यैकरसर्णवाय मगसे कस्मै चिदस्मै नमः ईशानदेव चरणाभरणेन निवीदामोदस्थिरयशगास्तपगोद्गमेन लीलासुखेन रचितं तव देव कृष्ण कर्णामृतं वहतु कल्पशतान्तरेऽपि इति श्रीकृष्णकर्णामृते प्रथमाश्वासगा समाप्तगा।